Sri Subramanya Bhujangam, Level 2, Stanza 29 to 33. मृगाः पक्षिणो दंशका ये च दुष्टाः, मृगाः पक्षिणो दंशका ये च दुष्टाः, तथा व्याधयो बाधका ये मदङ्गे, तथा व्याधयो बाधका ये मदङ्गे। भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे, भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे, विनश्यन्तु ते चूर्णितक्रौञ्चशैल, विनश्यन्तु ते चूर्णितक्रौञ्चशैल। मृगाः पक्षिणो दंशका ये च दुष्टाः, तथा व्याधयो बाधका ये मदङ्गे। भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे, विनश्यन्तु ते चूर्णितक्रौञ्चशैल। मृगाः पक्षिणो दंशका ये च दुष्टाः, तथा व्याधयो बाधका ये मदङ्गे। भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे, विनश्यन्तु ते चूर्णितक्रौञ्चशैल। जनित्री पिता च स्वपुत्रापराधम्, जनित्री पिता च स्वपुत्रापराधम्, सहेतेन किं देवसेनाधिनाथ, सहेतेन किं देवसेनाधिनाथ। अहं चातिबालो भवान् लोकतातः, अहं चातिबालो भवान् लोकतातः, क्षमस्वापराधं समस्तं महेश, क्षमस्वापराधं समस्तं महेश। जनित्री पिता च स्वपुत्रापराधं, सहेतेन किं देवसेनाधिनाथ। अहं चातिबालो भवान् लोकतातः, क्षमस्वापराधं समस्तं महेश। जनित्री पिता च स्वपुत्रापराधं, सहेतेन किं देवसेनाधिनाथ। अहं चातिबालो भवान् लोकतातः, क्षमस्वापराधं समस्तं महेश। नमः केकिनीशक्तये चापि तुभ्यं, नमः केकिनीशक्तये चापि तुभ्यं, नमश्छागतुभ्यं नमः कुक्कुटाय, नमश्छागतुभ्यं नमः कुक्कुटाय। नमः सिन्धवे सिन्धुदेशाय तुभ्यं, नमः सिन्धवे सिन्धुदेशाय तुभ्यं, पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु, पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु। नमः केकिनीशक्तये चापि तुभ्यं, नमश्छागतुभ्यं नमः कुक्कुटाय, नमः सिन्धवे सिन्धुदेशाय तुभ्यं, पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु। नमः केकिनीशक्तये चापि तुभ्यं, नमश्छागतुभ्यं नमः कुक्कुटाय, नमः सिन्धवे सिन्धुदेशाय तुभ्यं, पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु। जयानन्दभूमन् जयापारधामन्, जयानन्दभूमन् जयापारधामन्, जयामोघकीर्ते जयानन्दमूर्ते, जयामोघकीर्ते जयानन्दमूर्ते। जयानन्दसिन्धो जयाशेषबन्धो, जयानन्दसिन्धो जयाशेषबन्धो, जयत्वं सदा मुक्तिदानेशसूनो, जयत्वं सदा मुक्तिदानेशसूनो। जयानन्दभूमन् जयापारधामन्, जयामोघकीर्ते जयानन्दमूर्ते, जयानन्दसिन्धो जयाशेषबन्धो, जयत्वं सदा मुक्तिदानेशसूनो। जयानन्दभूमन् जयापारधामन्, जयामोघकीर्ते जयानन्दमूर्ते, जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेश सूनो। भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य पठेद्भक्तियुक्तो गुहं सम्प्रणम्य। सपुत्रान् कलत्रं धनं दीर्घमायुः सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत्स्कन्दसायुज्यमन्ते नरः सः लभेत्स्कन्दसायुज्यमन्ते नरः सः। भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत्स्कन्दसायुज्यमन्ते नरः सः। भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत्स्कन्दसायुज्यमन्ते नरः सः।